करिष्यामि सिद्धिर्भवतु मे सदा। ओम्। अद्य काचन जनाः नूतनाः सन्ति। अहं चिन्तयामि सूचना आगता यत् अद्य अपि नूतनछात्राः सन्ति। तु एकं वारं हैण्ड् रेस् कुर्वन्तु ये जनाः नूतनाः सन्ति। पूर्वं परिचयः अस्माकं भवेत्, अनन्तरं चलामः, अनन्तरं पठामः। कहाँ कहाँ सन्ति अत्र नूतनाः? नए जो लोग आज जुड़े हैं, जिनकी आज पहली कक्षा है ये, वो हैंड रेज करेंगे। स्वस्य परिचयं कुर्मः, स्वस्य परिचयं वदामः। हाँ, पहला स्वस्य नाम। मम नाम, मम नाम, मम नाम, मम नाम तेजस्विनी, मम नाम तेजस्विनी नाम। और दूसरा कुतः, कहाँ से हैं आप, है ना? तो अहम देहलीतः अस्मि, देहलीतः अस्मि, व अहम जवाहरलाल नेहरू विश्वविद्यालयतः अस्मि। के सन्ति अत्र नूतनाः? हाँ, सुप्रिया रॉय महोदया, स्वस्य परिचय। सुप्रिया जी। नमो नमः मधुते। मेरा नाम सुप्रिया है, मैं मथुरा से हूँ। संस्कृते एव कुर्मः न, संस्कृतेन। अत्र संस्कृतकक्षा अस्ति, संस्कृतेन प्रयासं कुर्मः। तथा नास्ति कि दोषाः न भवेत्, दोषाः तु भविष्यन्ति। अस्तु, मथुरातः अस्ति भवती। अस्तु, अरुणा जी भवती। अरुणा जी। मम नाम अरुणा, अहं बेङ्गलूरु नगरे वसामि। बेंगलुरु रिपीट क्लास, ये शिविर प्रथम क्लास मेरा, लेकिन ये मेरा रिपीट है। मैं पहले ज्वाइन करके खत्म नहीं किया, एग्जाम नहीं खत्म किया, तो दोबारा ज्वाइन किया है, रिपीट क्लास। सम्यक सम्यक, चिंता नास्ति। लेकिन यहाँ पे पहला कक्षा। सम्यक। सुरेश जी। मम नाम सुरेशः, अहं सूरतः अस्ति। सूरततः अस्ति। अस्तु, सूरततः अस्ति भवान्। सम्यक् सुरेश महोदय। अभिनव जी। नमो नमः महोदय। मम नाम अभिनव अस्ति। मैं वाराणसी से हूँ, और क्या मम पार्श्वे पुस्तकं नास्ति इति द्वितीयं कक्षा अस्ति। पुस्तकं नास्ति? किमर्थं पुस्तकं नास्ति? प्रवेश पुस्तकं, संस्कृत भारती के जो प्रवेश पुस्तक है वो अभी मेरे पास नहीं आया जी। इदानीं पर्यन्तं भवान् प्राप्तवान्? चंद्रवदन महोदय। मम नाम चंद्रवदन, अहम चंद्रवदन जी फ्रॉम बावला, अहमदाबाद। चलचित्रं दर्शयतु कृपया। चलचित्रं किं चलचित्रं श्रीनाथ महोदय? न, तस्य मुखं न दृश्यते। ओ तत् आम् परिचयः अस्ति तो पूर्वं मुखं तु भवेत्, मुखोद्घाटनं। चंद्रवदन जी, अस्तु। भवान् अहमदाबादतः अस्ति? अहमदाबाद। चंद्रवदन महोदय, अस्तु। ऐश्वर्या महोदय। नमो नमः। मम नाम ऐश्वर्या, अहं मुम्बै नगरे वसामि। मुम्बै नगरे वसति ऐश्वर्या महोदय, अस्तु। नम्रता महोदय। सर्वेभ्यः नमो नमः। मम नाम नम्रता, अहम दिल्ली नगरे वसामि।
भवती देहलीनगरे वसति। अस्तु, सम्यक्, समीचीनं। नमो नमः सर्वेभ्यो। किञ्चित् यत् पूर्वम् अस्माभिः पठितं तत् वयं किञ्चित् कुर्मः, अग्रे सरामः। स्वागतं, परस्पर परिचयः। मम नाम, भवतः नाम। एकवारं वयं पश्यामः किं किम् अस्माकं सम्भाषणकक्षायां जातं, है ना, किं किं जातं। तो मम नाम, भवतः नाम, मम नाम, भवतः नाम, तत् अस्माभिः कृतम्। एकम् इतोपि कुर्मः। नहीं बोल रहे, राजमा चावल के अलावा कुछ नहीं मिलेगा, वो भी हम बाहर से मंगाएंगे। किसी ने इनको बोला है कि और कुछ नहीं मिलेगा, राजमा चावल मिलेगा, वो भी हम बाहर से मंगा रहे हैं। राजमा चावल तो कोई होटल में तो देता, कम से कम आप कुछ तो बोल। इतः कुर्मः आज अद्य। तत्र किञ्चित् समस्या अस्ति तत्र। तो इनको थोड़ा समझाओ ना कि क्या चीज आप वैसे कुछ मांग रहे हैं ना, एक निमिष। मेरे खाते में आएगा, कोई बात नहीं, पढ़ने दो, पढ़ लो, मैं दूंगा, जो भी मांगते हैं वो बात। आपने जो भी ऑर्डर करना कर दीजिए, ठीक है, और मुझे मेन्यू भी शेयर करना कि क्या क्या करवा रहे हैं, ठीक है। ऐसे ना हो कि कुछ एक्स्ट्रा डाल दें, और आप जो भी चाहिए आप बोल दो कि क्या चाहिए। ये बोल रहे हैं राइस भी है, चपाती भी है, येलो दाल भी है। हाँ, क्या क्या बता रहे हैं आप, जो भी आपको चाहिए आप। सर्वे पूर्वं तत् करोतु। मम यत् स्क्रीन् आगच्छति तस्य तत् पिन् करोतु, वा शिवनाथ महोदय भवान् करोतु पिन्। इतः पिन् न भवति। ठीक है, आप कर लो जो भी चाहिए अपने से। और अगर बाहर से खाओगे तो मम नाम, भवतः नाम, पूर्वं तत् कुर्मः। अभ्यासः यथा वदाली महोदय भवति। मम नाम तेजस्विनी, मम नाम तेजस्विनी, भवत्याः नाम किम्? मम नाम वडली पद्मा, भवतः नाम किम्? वदाली महोदय। भवत्याः नाम किम्? मम नाम वडली पद्मा, भवत्याः अस्तु, रोली महोदय। मम नाम तेजस्विनी, मम नाम तेजस्विनी, भवत्याः नाम किम्? मम नाम वडली पद्मा, भवत्याः नाम किम्? ध्वनि किमर्थं न श्रूयते, अहं चिन्तयामि। ध्वनि न आगच्छति वा? मम ध्वनि आगच्छति तत्र? आं महोदय, आम् आगच्छति। आगच्छति। रोली महोदय, भवतीमेव वदामि अहं। योगिता महोदय, भवती वदतु। मम नाम तेजस्विनी, मम नाम तेजस्विनी, भवत्याः नाम किम्? मम नाम योगिता कंवर। भवत्याः नाम मम नाम योगिता कंवर, भवत्याः नाम किम्? अस्तु, तादृशमेव भविष्यति। तो अहम इतः नामद्वयं स्वीकरिष्यामि, मतलब मैं दो नाम लूंगी और परस्परम परस्परम परिचयम, परस्परम परिचयम,
शेखर जी और अरुण जी। शेखर जी, अरुण जी। मम नाम शेखर, भवत्या नाम किम? मम नाम अरुणा, भवतः नाम किम्? मम नाम शेखर। मम नाम शेखरः। मम अत्र नाम संस्कृतं शेखरः। शेखरः, सम्यक्। नम्रता महोदय, किरण महोदय। मम नाम नम्रता, भवत्या नाम किम? मम नाम किरण, भवत्याः नाम किम्? भवत्या। मैम प्लीज चेक, भवत्याः या भवत्या? भवत्याः। त्याः, ओके। भवत्याः। ओके। भवत्याः। यस्य अस्य पार्श्वे प्रवेशः अस्ति, प्रवेशः तस्य पृष्ठे पश्यतु। पृष्ठे रूपमपि अस्ति। रूपाणि सन्ति। पृष्ठसङ्ख्या वदामि। म्यूट् भवतु, म्यूट् करोतु। पाठः अस्ति एकादश पाठः। तत्र पश्यतु, तत्र रूपाणि सन्ति। तु किं रूपमस्ति? तस्य मूलरूप किमस्ति? भवति। तु भवति इत्युक्ते दीर्घ ईकारान्त। तो कथं चलिष्यति? नदी सदृश। नदी पश्यतु, कुत्र अस्ति नदी रूपम्? ईकारान्त वा दीर्घ ईकारान्त यत्किमपि अस्ति तत् पश्यतु। चिन्तयामि नदी एतस्य रूप नास्ति। नदी, हाँ नदी नहीं है, अन्यत् भवेत्, चिन्ता नास्ति। दीर्घ ईकारांत कोई भी शब्द हो चलेगा। यथा स्त्री अस्ति, पश्यतु, स्त्री अपि तादृशी एव भविष्यति। ईकारांत स्त्रीलिंग। तो स्त्री अस्ति, स्त्री षष्ठी विभक्ते किमस्ति? स्त्रियाः। तादृशी एव अस्ति भवत्याः। समीचीनम्। ऐश्वर्या महोदया, राजगोपालाचारी महोदय, परस्परं परिचयम्। मम नाम ऐश्वर्या श्रीनिवासन, भवतः नाम किम्? मम नाम राजगोपालः। भवतः नाम किम्? मम नाम ऐश्वर्या। भवत्याः नाम किम्? भवत्याः नाम किम्? सम्यक्, समीचीनं। सुरेश महोदय, मुस्कान महोदय। मम नाम सुरेशः, भवतः नाम किम्? भवत्या। मम नाम मुस्कान, भवतः नाम किम्? मम नाम सुरेशः, भवत्याः नाम किम्? अलम्। मम नाम अस्तु, मुस्कान महोदय। मम नामः नास्ति। किमस्ति? मम नाम, केवल नाम। आनन्द। अस्तु, अनादि पौनः पुण्येन अहं करोमि। अनादि महोदय, इतोपि पीयूष्टि, परस्परं परिचयम्। मम नाम अनादिपुरुषः, भवतः नाम किम्? मम नाम पीयूषः, भवतः नाम किम्? मम नाम अनादिपुरुषः। समीचीनम्, उत्तमम्। तु परस्परं परिचयं जातम्। एकम् इतोपि सिद्धेश्वर महोदय, बबिता महोदय। मम नाम सिद्धेश्वरः, भवत्याः नाम किम्? मम नाम बबिता, भवतः नाम किम्? मम नाम सिद्धेश्वरः। स्पष्टता भवेत्। मम नाम, भवतः नाम किं, नाम किं न, तत् हिन्द्यां चलति। नाम किं, नाम किं। भवतः नाम किम्? मम नाम सिद्धेश्वरः, भवत्याः नाम
किम? मम नाम बबीता। भवतः नाम किम? भवतः नाम किम? सही उच्चारण है मैम? समय जातम्। मम नाम भवतः नाम, मम नाम भवत्याः नाम। सम्यक्। एकं पाठं पश्यामि अहम्। बालकः, एषः बालकः यदि पार्श्वे अस्ति, यथा पश्यामश्चेत् पुस्तकम्, एतत् पुस्तकम्, एतत् पुस्तकम्। ह्यः वयम् एकं रूपं पठितं, है न? एतत् पुस्तकम्, इदं पुस्तकम्, इदं एषः एषा एतत् तत् जातम्। अद्य अस्माकं किम् अस्ति? ह्यः वयं किं स्मरणं कृतवन्तः? इदम्, इमे, इमानि। इदं तु एतत् पुस्तकम्। इतोपि एतत् अपि वक्तुं शक्नुवन्ति, इदम् अपि वक्तुं शक्नुवन्ति। तो इदं पुस्तकम्। इदानीं नपुंसकलिङ्गं पश्यतु। नपुंसकलिङ्गं कथं? यस्य पृष्ठे भवति अम्, तथा। तो पार्श्वे पश्यतु किं किं नपुंसकलिङ्गे सन्ति वा नपुंसकलिङ्गे अस्ति। तो तत्र वदामः एतत् पुस्तकं वा तदपि नास्ति कि पार्श्वे भवेत्। किमपि चिन्तयतु, वदतु कि इदं कारयानम्, इदं लोकयानम्, इदं फलम्, तथा वदामः। कः वदिष्यति? आनन्दजी वदतु। इदम् पुस्तकम्। इदं पुस्तकम्। पुस्तकं त्यजतु। इदानीं न नूतनाः शब्दाः भवन्ति। वदतु। और एक कोई रेस्टोरेंट में आपको बताता हूँ नेम, अगर कोई अच्छा है, अगर आपको यथा वदामि इदं मस्तकम्, इदं ललाटम्, इदं चिबुकम्। सुप्रिया जी। इदं हाँ न चषकः न आगमिष्यति तत्र। चषकः न आगमिष्यति। चषकः अस्ति तर्हि अयं चषकः, अयं रामः, अयम् अरुणः, अयम् आनन्दः। अस्तु। इदं वदामः। इदं मुखम्, इदं मुखम्, इदं नेत्रम्। देवजीत जी। हेलो। इदम। हाँ जी राय जी, कोई रेस्टोरेंट खाने के लिए इदं मम नेत्रम्। इदं नेत्रम्। इदं मम नेत्रम्। नेत्रम्। अस्तु। सुप्रिया जी। इदं मम। सुप्रिया जी। इदं नेत्रम्। इदं मुखम्। शृंगिनी जी। अस्तु भवतु। शृंगिनी जी। इदं पत्रम्। इदं पत्रम्। गृहम्। इदं गृहम्। इदं पर्णम्। इदं जलम्। इदं जलम्। इदं जलम्। अस्तु। रचना जी। इदं व्यजनम्। इदं व्यजनम्। आम् आम्। ग्रीष्मकालः अस्ति, आवश्यकता भवति। नम्रता जी। इदं फलम्।
फलम फलम इदम इदं फलम फलम इदं फलम फलम समीचीनम् उत्तमम् हा अग्रे इदम् इदम् इदानीम् इदम् इमे इमानि तत् अस्माकं रूपम् आसीत् है न इदम् इमे इमानि इदानीम् इमानि इमानि फलानि है न पश्यतु पुस्तकं पुस्तकं पुस्तकम् इतोपि पुस्तकम् अस्ति तु पुस्तकानि पुस्तकानि है न पुस्तकानि तु इमानि पुस्तकानि इमानि पुस्तकानि पुस्तकं जातम् इमानि पर्णानि यदा तद् भवति वसन्त ऋतु भवति वा पर्णानि भवन्ति पर्णं पर्णं बहुत सारे पत्ते तो पर्णानि इमानि पर्णानि अद्वैत जी अद्वैत महोदय इमानि फलानि स्वाभाविकाः न भवन्ति अद्वैत महोदय अस्तु अस्तु किं वदति महोदय एकवारं पुनः वदतु इमानि फलानि इमानि फलानि फलानि नास्ति फलानि नास्ति फलानि इमानि फलानि स्वाभाविकाः न भवन्ति मैन मेड भवन्ति आर्टिफिशियल किं स्वाभाविकानि किम् आर्टिफिशियल भवति फ्रूट्स फर्टिलाइजर्स आर्टिफिशियल तत् सम्यक् सम्यक् आर्टिफिशियल न वक्तुं शक्नुमः तत् मिश्रणम् अस्ति परञ्च आर्टिफिशियल नास्ति चिन्ता नास्ति इमानि फलानि सम्यक् सम्यक् इमानि फलानि अग्रे न वदामः अभी पूर्ण वाक्य नहीं बोल रहे हैं केवल हम बोल रहे हैं एषः चषकः इदं पुस्तकम् इदं पुस्तकम् इमानि पुस्तकानि इदं फलम् इमानि फलानि आगे नहीं तत् श्वेतपत्रं पत्रं भवति पत्रं श्वेतपत्रं पत्रं पत्रं पत्रम् इमानि पत्राणि तादृशी तान्या जी तान्या भगिनी आं महोदय इमानि कन्दुकानि इमानि कन्दुकानि इदं कन्दुकम् इमानि कन्दुकानि सम्यक् अजय जी इदम् इमानि इदम् उपनेत्रम् इदम् उपनेत्रम् इमानि उपनेत्राणि सम्यक् इदं कृष्णफलकम् अत्र नास्ति परञ्च भवति इदं कृष्णफलकम् इमानि कृष्णफलकानि कृष्णफलकानि सम्यक् इदम् इमानि इदानीं कुत्र चलामः स्त्रीलिङ्गे चलामः अभी पीछे से चल रहे हैं ना तो स्त्रीलिङ्गे चलामः तो स्त्रीलिङ्गे किं भवति इयम् इयम् इमे इमाः इयम् इमे इमाः है ना स्त्रीलिङ्गे किम् इयं यथा एषा कर्तरी एषा कर्तरी अयं कर्तरी इयं कर्तरी है ना एषा कर्तरी अयं इयं कर्तरी इयं एषा लेखनी एषा लेखनी एषा लेखनी एषा लेखनी इयं लेखनी इयं लेखनी एषा कूपी इयं कूपी इयं इयं हाँ एषा मापिका इयं मापिका इयं मापिका इयं एषा छुरिका छुरिका इयं छुरिका एषा बाला इयं बाला वा एषा बालिका इयं बालिका इयं बालिका लेखनपट्टिका तो एषा लेखनपट्टिका इयं लेखनपट्टिका इयं
पत्रसूची, पत्रसूची भवति, तु पत्रसूची, एषा पत्रसूची, इयं पत्रसूची। मुस्कान् जी वदतु। एषा द्विचक्रिका, इयं द्विचक्रिका। उत्तमम्, बहु उत्तमम्। एषा द्विचक्रिका, इयं द्विचक्रिका। शुभम जी। एषा उत्पीठिका, इयम् उत्पीठिका। इयम् उत्पीठिका। रचना जी। इदं सस्य, इमानि सस्यानि। हाँ, सस्यं, सस्यः न सस्यः भवति खलु, फसल यद् भवति सस्यः। सस्य इदं, इमानि सस्यानि। सस्यानि, सस्यः, सस्यं, सस्यः एव भवति। तु सस्यः पुल्लिङ्गम् अस्ति, नपुंसकलिङ्गं तु नास्ति न, सस्यः अस्ति, सस्यं नास्ति। फलं, फलम्, इदं फलम्, इमानि फलानि। सस्यः अग्रे आगमिष्यति स्त्रीलिङ्गात् अनन्तरम्। इयम्, इयं वदतु। इयम्, इयम् अग्निपेटिका नास्ति मम पार्श्वे, परञ्च अग्निपेटिका न माचिस् यद् भवति। एषा अग्निपेटिका, इयम् अग्निपेटिका। विशाल जी वदतु। एषा मालिका, इयं मालिका, इमे मालिके, इमाः मालिकाः। इमाः मालिकाः। सम्यक् अस्ति, अग्रे भवति, परञ्च सम्यक् अस्ति, चिन्ता नास्ति। इतोपि कः वदिष्यति? दीपिका जी वदतु। एषा लता, इयं लता। हाँ, इयं लता, बहु सम्यक्। अस्तु, एषा महिषी, महिषी जानाति? महिषी, महिषी एकं तु महिषी भवति भैंस यद् भवति, महिषः, महिषी। एकं भवति महारानी यद् भवति, तु उनको भी महिषी तत् वदामः। तु महिषी, एषा महिषी, इदं महिषी। किं किम् इतोपि अस्ति अत्र? अजा, एषा अजा, इदम् अजा, इयम् अजा, इयम्, इदं तु नपुंसकलिङ्गे, इयम्, इयम्, इतोपि इयम्। इदानीं पञ्चम, पञ्चम, पञ्चशब्दः वदामः। देवजीत जी वदतु। इयम्, ना ध्वनि नागच्छति। अस्तु, भवान् म्यूट् भवतु, अनन्तरं पृच्छामः। इदानीं नागच्छति ध्वनि। एषा कपाटिका, इयं कपाटिका। इयं कपाटिका, बहु सम्यक्। इयं कपाटिका। एषा कपाटिका, इयं कपाटिका। इयं कपाटिका, सम्यक्। शिञ्जिनी जी। एषा कपाटिका, इयं कपाटिका। इयं कपाटिका। पञ्चमवारम् एकमेव न वदामः, 5 भिन्नं भिन्नम् उदाहरणं भवेत्। रोली जी, रोली जी भवती। एषा, एषा सुता, इयं सुता। एषा सुता, इयं सुता। इयं प्रतिमा, इमे। इयं प्रतिमा, इयं किं भवितुं शक्नोति? चटका, इयं चटका, इयं रेखा, आम्, इयं रेखा। शिञ्जिनी जी भवती वदतु। इमे प्रतिमे और इमाः प्रतिमाः। हाँ, इमाः अग्रे कुर्मः, पूर्वम् इयम्, इयं स्पष्टं भवेत्। इयम्, इयं प्रतिमा, इयं जिह्वा, इयं माता, इयं लेखनी। इयं लेखनी। अग्रे इयं नासिका, इयं जिह्वा, इयं जिह्वा। अस्तु, इयं हरिकिशन जी। इयं, इयं वैद्या, एषा वैद्या।
इयं वृद्धा एषा वृद्धा इयं सरिता एषा सरिता इयम् इयम् इयं वृद्धा एषा वृद्धा इयं वृद्धा सम्यक् इदानीम् इयम् इमे इमाः इमाः कर्तरी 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 इमाः कर्तर्यः इमाः कर्तर्यः इयं बालिका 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 इमाः बालिकाः इमाः बालिकाः लेखनी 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 इमाः लेखन्यः इमाः लेखन्यः इमाः इमाः वदिष्यामः किरण्जी वदिष्यामः एषः एषा गृहिणी इयं गृहिणी एषा उत्पीठिका इयम् उत्पीठिका एषा जवनिका इयं जवनिका जवनिका एषा नट जवनिका एषा नटी इयं नटी एषा कर्तरी इयं कर्तरी उत्तमं समीचीनम् इन्हीं को परिवर्तित कीजिए यथा किमस्ति जवनिका इयं जवनिका इमे इमाः जवनिकाः बहुवचने आं महोदय इमाः जवनिकाः इमाः उत्पीठिकाः इमाः गृहिण्यः गृहिणी नदी नद्यः गृहिणी गृहिण्यः गृहिण्यः कर्तरी कर्तव्यः तो इमाः गृहिण्यः इमाः गृहिण्यः इमाः गृहिण्यः इमाः कर्तर्यः बहु उत्तमम् इमाः लेखन्यः सम्यक् सम्यक् धन्यवाद महोदय आम् दिव्यांश जी इमाः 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 सन्ति इमाः विद्युत् किं पुनः पुनः वदतु एकं वारम् इमाः विद्युत् न न न न विद्युतः विद्युतः अत्र नास्ति लेखनी इव कूपी घटी अंकनी व लता पुष्पा माला इमा निशा इमा परीक्षा इमा इमाः परीक्षाः इमाः परीक्षाः भवान् कक्षायां नास्ति अहं चिन्तयामि अन्यत् कार्यं करोति नास्ति अत्र भवतु सुप्रिया जी इमाः इमाः ईशा देव इमाः देवी इमाः देवी इयं देवी इमाः देव्यः इमं देवी इयं भवती अपि कक्षायां नास्ति इयं देवी इमाः देव्यः इयं देवी देव्यः इमाः देव्यः इमाः देव्यः आम् आम् कूपी एषा कूपी
इयं ईशा कूपी। एषा कूपी इयं कूपी हाँ, और इमाः कूप्यः। इमाः कूप्य कूप्यः। कूप्याः आम् आम् ऐश्वर्या कूप्याः जी। हाँ अस्तु ऐश्वर्या महोदया। इयं इयं स्थालिका इमाः स्थालिकाः इयं नदी इमाः नद्यः इयं स्त्री इमाः स्त्रियः स्त्रियः इयं छुरिका इमाः छुरिकाः इयं जननी इमाः जनन्यः सम्यक्। ललित महोदय। इयम् इमाः इयं घटी इमाः घट्यः घट्यः इयं घट्यः इयं द्रोणी इमाः द्रोण्याः द्रोण्यः न पश्यतु अत्र द्रोण्यः शृणोतु द्रोण्यः इमाः द्रोण्याः द्रोण्याः न द्रोण्यः द्रोण्यः इयं लेखनी इमाः लेखन्यः लेखन्यः अस्तु लेखन्यः जातम् अस्माकं तु नपुंसकलिङ्गे जातं स्त्रीलिङ्गे जातं इदानीं पुल्लिङ्गं भविष्यति इदं न अयम् इदं तु नपुंसकलिङ्गे आसीत् अयम् अयम् अयं बालकः अयं पुरुषः अयं नेत्रः अयं केशः अयं किं वक्तुं शक्नुमः अयम् अत्र न मिलति अपि अयं सुधाखण्डः इदानीं नास्ति परञ्च सुधाखण्डः अयं सुधाखण्डः अयं सुरेशः अयं हरिः अयं पीयूषः अयं ललितः अयं शेखरः तादृश इतोपि अयं दन्तः अयं पितामहः अयं पिता न तत्र भिन्नं भविष्यति अहं चिन्तयामि तद् भिन्नम् अयं वदतु अयं लोहकारः अयं स्वर्णकारः अयं कः वदिष्यति कुसुम जी वदतु अयं लेखिकाः अयं पुनः वदतु अयं किम् अयं चर्मकारः अयं चर्मकारः अयं नर्तकः अयं नर्तकः अस्तु जनप्रिया जी अयं सेवकः अयं भक्तः अयं लोहकारः अयं मूकः अयं रजकः पूर्वं किम् आसीत् रजकात् पूर्वं मूकः अयं मूकः अयम् अनुजः अयं पुत्रः अयम् अग्रजः कः वदिष्यति पीसी कः आसीत् फाल्गुनी जी अयं मातुलः अयं पुत्रः अयं कन्दुकः न कन्दुकं भवति कन्दुके कन्दुकानि कन्दुकः अपि भवति कन्दुकः कुत्र भवति उभयपदी नास्ति द्वयोः मध्ये न आगच्छति कन्दुकं कन्दुकः न श्रुतं मया उभयपदी किं भवति उभयपदी तत्तु अन्यत् विषयः अस्ति उभयपदी न अत्र न आगमिष्यति कन्दुकम् एव अस्ति
तत् वक्तुं शक्नुमः यथा तटः तटी तटं भवति तादृशानि शब्दाः तादृशाः शब्दाः अपि भवन्ति। कन्दुकं न जानामि तत्र आगमिष्यति वा न। काचित् शब्दाः भवन्ति यथा तटः अपि तटः तटी तटं, तो तस्य लिङ्गपरिवर्तनं भवति। सम्भाषण शिबिरे अहं श्रुतवती। सम्भाषण सम्यक् भवेत्। अस्तु, सहोदरः, पौत्रः, अयं सहोदरः, अहं पुत्रः, अहं नहीं अयम् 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 अयं पुत्रः, अयं पितामहः, चलति। अयं पितामहः, अयं स्नेहितः, मम स्नेहितः, अयं स्नेहितः। अस्तु, प्रियंका प्रियंका महोदय, प्रियंका जी। अयम् अयं शिक्षकः, अयम् अध्यापिकः। पुनः वदतु, पुनः किम् आसीत्? शिक्षकः, शिक्षिका तु जातम्, इयं शिक्षिका, अयं शिक्षकः। अग्रे अयम् अध्यापकः, अयं मुखः, अयं केशः, अयं केशः। न ज्ञातं मया। वर्तनी वदतु किमस्ति? अयं केशः। अस्तु, भवतु, भवेत्। न जानामि किमस्ति। निहारिका जी, अयं जनकः, अयं दन्तफेनः, अयम् आसन्दः, अयं चषकः, अयं चमसः, अयं कण्डूलः, अयं पितृव्यः, अयम् अश्वः, अयं धनस्यूतः। धनस्यूतः, बहु सम्यक्, उत्तमं। तादृशः भवेत्, झटिति आगच्छेत्, 5-6 ऐसे, अयं स्यूतः, अयं पुरुषः, अयम् एवम् एवं कृत्वा आगच्छेत्। पार्थ महोदय, पार्थ जी वदतु। अयं बर्गरः, अयं पिज़्ज़ा। न तत् न भवितुं शक्नोति। What are the Sanskrit words for burger, pizza, sandwich? पश्यतु, संस्कृतं कदा आसीत् अस्माकं? कदा? बहु पूर्वम् आसीत्। यदि वयं पश्यामः तु तत् न भवति। अब जैसे अस्माकं वेद अस्ति, वेद पुराण, तो ते पृच्छन्ति, इंग्लिश में भी तो हो सकता है ना, वो भी दे कैन आल्सो आस्क कि व्हाट विल बी द वेद इन इंग्लिश। देयर इज नथिंग वेद इन इंग्लिश, दे जस्ट यूज वेद वर्ड by doing it transliteration, na? So it doesn't happen with nouns. Nouns are there, that name only, na? We use those names with the transliteration work. परंच कुत्र कुत्र किं भवति कि इदानीं ग्लोबल बहुत मतलब ऐसा हो गया है विश्व की, इतना ज्यादा सब पास में ही है, तो तत्र भवति कि इसका सब प्रयोग होते हैं। जैसे किमस्ति कर्गदं, तो कर्गदम् अत्रापि अस्ति, कर्गदं तत्रापि अस्ति। कुत्र? पश्चिमे, तत्रापि अस्ति। तो ते अपि कर्गदं प्रयोगं कुर्वन्ति, वयमपि कुर्मः। परञ्च यथा बर्गर, किं किं पिज़्ज़ा, ते खादन्ति केवलं, किं मैदा, ते एव खादन्ति। तेषां पार्श्वे अस्ति एव न, है न, संसाधन एव न सन्ति तत्र, तो ते केवलं रोटी खादन्ति। किं क्या रोटी क्या बोलते हैं, इदानीं न आगच्छति। ते केवलं मैदा खादन्ति। अत्र न आसीत् पिज़्ज़ा बर्गर, आवश्यकता एव नासीत्। कितना हमारे पास संसाधन थे, इतने कि हम इतना दूध था कि हम लोग शिवलिंग पे चढ़ाते थे, इतना कुछ था। तो
तदासीत् कि अस्माकं पार्श्वे न आसीत् बर्गर् पिज़्ज़ा वा अस्माकं नासीत् तत् तु एतदर्थम् अस्माकं कोशाः यत् अस्ति कोश ग्रंथ तो तत्रापि नास्ति बर्गर पिज़्ज़ा। इदानीं बर्गर पिज़्ज़ा यदि हम तत्र कोई लेख लिख रहे हैं मान लीजिए संस्कृत में उसमें प्रयोग कर रहे हैं तो कथं प्रयोगं कुर्मः तत्र लिखामः बर्गर इति पिज़्ज़ा इति एवं लिखामः है ना तथा अग्रे ऐसे ही उनके पास वेद नहीं है जैसे हमारे पास बर्गर पिज़्ज़ा नहीं है ते वेदाः न तत्र वेदाः न सन्ति तो ते किं लिखन्ति वेदा लिखन्ति खलु रामायण महाभारत ते लिखन्ति सम्यक् कुत्र स्मः वयं अयं है न अयं अस्तु लक्ष्यजी अस्ति लक्ष्यजी वदिष्यति लक्ष्यजी वदतु अयं अयं दन्तकूर्चः अयं दन्तकूर्चः लक्ष्यजी सम्यक् सिद्धेश्वर जी हाँ सिद्धेश्वर जी बहुवचने यदा चषकाः अयम् इमौ इमे अयम् इमौ इमे तो इमे चषकाः इमे चषकाः इमे औषधाः न औषधि भवति न खलु औषधि तो इयम् औषधि इयम् औषधि इमाः औषध्यः ठीक है इमे न भवति न पचति वदतु किमपि वदतु पश्यतु कुत्रापि ललाटः इमे ललाटाः इमे दन्ताः हाँ इमे दन्ताः इमे हेडफोन क्या कहेंगे कर्णपिशाचः तद् भवति इयरफोन्स् यद् भवति कर्णपिशाच एकमस्ति तो कर्णपिशाचाः इमे पीसीजी भवान् वदतु इमे अयम् इमौ इमे हाँ म्यूट अस्ति भवान् अनम्यूट भवतु पूर्वम् न भवान् म्यूट एव अस्ति तावत् जनप्रिय महोदय भवती वदतु इमे कर्णकुण्डलः कुण्डलं भवति इदं कर्णकुण्डलम् इमानि कर्णकुण्डलानि पश्यतु किं किम् अस्ति पार्श्वे पश्यतु सबसे ज्यादा पुल्लिंग के शब्द होते हैं अत्र पुल्लिंग शब्दाः एव नागच्छन्ति किमर्थं नागच्छन्ति भाई गजाः इमे कुक्कुरः भवति कुक्कुराः इमे मयूराः हस्तः अस्ति इमे हस्ताः कपोलः अस्ति इमे कपोलाः कुसुम जी वदतु एस कुमार जी वदतु Sorry, I didn't unmute. इमे कपाटिकाः इमे वाटिकाः न कपाटिका इयं कपाटिका इमाः कपाटिकाः इमाः कपाटिकाः इमे वदतु इमे चमसः इमे चमसाः चषकः इमे चषकाः इमे छात्राः इमे सुधाखण्डाः इमे सुधाखण्डाः इमे ग्रन्थालयाः
ग्रन्थालयः, हाँ ग्रन्थालयाः। सम्यक्। दिव्यांश वदतु। इमे। महोदय अहं वदामि। इमे सुराः। इमे सुराः। सुराः, हाँ सुरा भवति देवाः। वेदाः। इमे वेदाः। सम्यक्। इमे सागराः। सागरः, सागरं भवति, अस्तु सागराः। इमे शिवाः। इमे शिवाः। सम्यक्। इमे शिवाः। इमे अध्यापकाः। इमे कृषकाः। इमे बालकाः। इमे घनाः। घनाः। घन बादल को घनाः। हाँ बादल को घन बोलते हैं ना। हाँ घन घन वक्तुं शक्नुमः। घनाः। सम्यक्। हाँ अग्रिम विषयं पश्यामः। अस्माकं जातं यत् यत् आसीत् तत् अस्माकं जातम्। इमे इमाः किं किम् आसीत्? अयम् इमौ इमे इयम् इमे इमाः इदम् इमे इमानि। सम्यक्। अग्रे पश्यामः किम् अस्ति अद्य पाठः। अद्य किञ्चित् संख्या अपि कुर्मः, संख्यां कुर्मः। संख्याविषये अस्माकं किञ्चित् स्पष्टता भवेत्, है न? संख्या 1 2 3 4 5 7 5 6 7 8 9 10। पूर्वं 10 पर्यन्तं स्पष्टता भवेत्, है न? अत्र 69 पर्यन्तम् 69 अस्माभिः संख्या अस्ति तु 69 जनाः वदिष्यन्ति। अस्तु 10 पर्यन्तम् 1 2 3 4 5 7 8 9 10 इतोपि अस्माभिः कृतं, है ना? हमने कर लिया है संख्या, तो किञ्चित् झटिति वदामः। 1 2 3 4 5 6 7 8 9 10, है ना? षट न भवेत्। पश्यतु अहं कथं वदामि, पहले सुनना है कि कैसे मैं बोल रही हूँ, है ना? कहाँ मैं षट बोल रही हूँ या षट बोल रही हूँ, कहाँ 7 8 बोल रही हूँ, है ना? अ का उच्चारण हो रहा है तो। और तत्र पश्यतु अपि संख्या एकवारं पश्यतु कुत्र अस्ति, अहं न अस्ति अत्र संख्या। एकवारं भवतः पश्यतु स्वयं। महोदय मेरे पास बुक नहीं है अभी, तो आप जो भी आज करा रहे तो आप क्या वो टॉपिक मतलब भेज सकते हैं ग्रुप में? हाँ चिन्ता नास्ति। अद्य किञ्चित् मम लैपटॉप मध्ये चार्जिंग नास्ति, तु श्वः अहम् एकवारं पीपीटी दर्शयामि। पीपीटी मध्ये आगमिष्यति, भवती स्क्रीन शॉट स्वीकरोतु श्वः न श्वः न अनन्तरं यदा कदापि कक्षा भविष्यति तु आम् 30 पश्यतु 32 अस्ति, 32 पृष्ठे अस्ति संख्या 32 पृष्ठे। यदि कोऽपि कर्तुं शक्नुवन्ति तु एकम् इतोपि करोतु कि 1 2 3 कृत्वा तत्र चैट मध्ये कमेंट मध्ये लिखतु अपि, है ना? 1 2 और शुद्धं लिखतु, शुद्धं तु एषा महोदया पश्यति अपि तत्र न आगमिष्यति तो चैट मध्ये लिखतु, भवतः अपि स्पष्टता भविष्यति। अग्रे चलामः। एकमेकं कृत्वा पूर्वम् अहं वदामि, अनन्तरं सारे बोलेंगे, है ना? एकमेकं कृत्वा 1 2 3 4 5 6 7 8 9 10। 1 2 3 4 5 6 7 8 9 10। स्पष्टम्? 1 2 1 2 त्रीणि चत्वारि पञ्चम षष्ठ सप्तम अष्ट नव दश। कः वदति? इदानीं न वदामः, मैं बोल रही हूँ केवलं, है ना? और इतः अहं नाम स्वीकरिष्यामि, अनन्तरं वदामः, है ना? मैं नाम बोलूंगी, उसके बाद बोलना है, ठीक है? राकेश जी
झटिति वदति साई ज्योति जी। एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश। बहु उत्तमं। दिनेश जी। नास्ति दिनेश, कोऽपि अन्य आसीत् वा? किरण जी। एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश। उत्तमं। योगिता जी। एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्तम अष्ट नव दश। सप्तम न, सप्त अष्ट नव दश। हाँ वदाली जी। सप्त अष्ट नव दश। अहं वदामि वा? आम्। एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश। उत्तमं, बहु उत्तमं। इतोपि किं भवेत् कि वयं तत्र भवामः, तो ऐसा नहीं है कि एक बार हुआ है तो हम एक ही बार अभ्यास करेंगे। हमारा अभ्यास कितनी बार होगा? कः वदिष्यति? कितनी बार हमारा अभ्यास होगा? यहाँ यदि 60 व्यक्ति हैं, 60 पर्यन्तम् अस्माकं संख्या अस्ति, तो 60 बार हमारा अभ्यास होगा। अस्तु, अग्रे। अद्वैत महोदय। एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश। बहु उत्तमम्। अजय जी। एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश। सप्त अष्ट नव दश। राजगोपालाचार्य जी। सप्त अष्ट नव दश। एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश। रचना जी। एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश। षट् न, पञ्च षट् सप्त अष्ट। षट् केवलं न, षट् न। रोली जी, रोली महोदय। एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश। बहुत उत्तम। एस कुमार जी। महोदय, गीतमाध्यमेन अपि वक्तुं शक्नुमः वा? कथमपि वद। एकं द्वे वदन्तु सर्वे त्रीणि चत्वारि आनयवारि पञ्च षट् कराभ्यां भट् सप्त अष्ट कर्तव्यनिष्ठ नव दश भाषायां प्रवेश। सम्यक्। सुप्रिया जी। एकं द्वे भवती अभ्यासं करोतु, है ना? शृणोतु पूर्वं शृणोतु, है ना? जब सब बोल रहे हैं ना, तो उनका सुन के अभ्यास करो पूर्वं। कुसुम जी। एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश। फाल्गुनी जी। एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश। उत्तम। शिंजिनी जी। एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश। देवजीत जी। देवजीत जी। म्यूट करना है। समस्या वर्तते। सुप्रिया जी। एकं द्वे
एकं द्वे त्रीणि चत्वारि पञ्चम षट् सप्त अष्ट नव दशम। पञ्चम षट् सप्त अष्ट नव दश। अस्तु, समय जातम्। जिनका बचा है श्वः कुर्मः, अद्य समय जातम् अस्माकं। शिवनाथ जी, भवान् अस्ति वा? किम्? अस्तु, शान्तिमन्त्रानन्तरं प्रश्नाः भविष्यन्ति। शान्तिमन्त्रं कुर्मः। लक्ष्यजी, शान्तिमन्त्रार्थमहं लक्ष्यम् आह्वयामि। लक्ष्यम् अस्माकं विस्तारकः अस्ति संस्कृतभारत्यां। सः शान्तिमन्त्रं कारयिष्यति। शान्तिमन्त्रः। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। एकमेकं हस्तौ उन्नयन्तु कृपया। जी अरुणा जी, बोल। हरिओम। मेरा टर्न आया ही नहीं आज, लेकिन मैंने प्रैक्टिस किया, म्यूट में प्रैक्टिस किया। जिनके प्रश्न है ना वही अभी हैंड रेज करेंगे, ठीक है? बाकी लोग म्यूट रखेंगे। वडाले जी। जी फागुनी जी। श्वः वर्गः भविष्यति वा महोदय? न, श्वः कक्षा नास्ति। शनि रविवासरे एव कक्षा भवति। सम्यक् महोदया उक्तवती। सम्यक्। किं श्वः कक्षा अस्ति वा? हाँ, सा उक्तवती, इसलिए मैंने पूछा। सूचयिष्यामि, चिन्ता नास्ति, समूहे प्रेषयामः। अस्तु, धन्यवादः महोदय। नम्रता जी। वीडियो ऑन करो तो। वीडियो ऑन करो तो। हेलो, हाँ वीडियो ऑन करो तो। अच्छा, तो यह है, ये अयम में भी आता है और एशा में भी ये आता है। फर्क क्या है दोनों में? दोनों में कोई फर्क नहीं है, बस लिखने में अंतर है। किसमें? लिखने में अंतर आएगा केवल। तो अयम कब यूज करेंगे और एशा कब यूज करेंगे? नहीं, कल भी बताया था मैंने। जब काव्य रचना करते हैं, जब छंदबद्ध हम कोई श्लोक लिखते हैं, तो उसमें हमें वर्ण की आवश्यकता होती है कि वो श्लोक कितने वर्ण में पूरा करना है। यदि हमको वहाँ पर सह की आवश्यकता है, एक वर्ण है, और अयम की आवश्यकता है तो दो वर्ण है। तो दो वर्ण की आवश्यकता होगी तो अयम का प्रयोग करेंगे, और एक की आवश्यकता होगी तो सह का प्रयोग करेंगे। नहीं, पर आज महोदया जी तो वो कुछ बता रही थी, एशः ये और अयम ये, तो यह और अयम और एशः कब लगाएंगे? दोनों समान है, कहा तो समान है। एशः और सह में अंतर है, इसमें कोई अंतर नहीं है। एशः और सह में अंतर होता है। एशः मतलब हो गया पास के लिए, और सह हो गया दूर के लिए। एशः कहाँ पर है सर इसमें? अभी आगे पढ़ेंगे आप, ठीक है? अच्छा, ओके। अयम और सह अभी ये जान के रखिए, दोनों असमान ही है, कोई अंतर नहीं है। अच्छा, ठीक। जी दीपिका जी। नमो नमः महोदय। मैंने एक्चुअली फरवरी के प्रवेश परीक्षा के लिए रजिस्टर करा था और संभाषण शिविर भी अटेंड करा था, पर मैं ऑनलाइन क्लास में नहीं आ पाई थी। तो फिर मैं अभी ये अगस्त के लिए मैंने फिर दोबारा